निकले प्रेम प्रवाह की जय हो। गुरुदेवों की अमर शक्ति से निकले प्रेम प्रवाह की जय हो। भोजप्रबन्धे अन्तिमः पाठः इत्युक्ते इदानीं समापनं कुर्मः। यावत् समाप्तं न भवति तावत्पर्यन्तं कक्षा किञ्चिदेव अस्ति, चिन्ता करणीया नास्ति। अग्रिमा कथा अस्ति इदानीम्। अन्यदा भोजो राजा धारानगरे एकाकी विचरन् कस्यचित् विप्रस्य गृहं गत्वा तत्र काञ्चन पतिव्रतां स्वाङ्के शयानं भर्तारम् उद्वहन्तीम् अपश्यत्। स्वीयैः वाक्यैः प्रथमं वदामि। भोजराजः मध्ये मध्ये कदाचित् तेनैव वेषेण अथवा कदाचित् वेषपरिवर्तनं कृत्वा नगरे सर्वत्र भ्रमणं करोति स्म। एवमेव कदाचित् सः नगरे भ्रमणं कुर्वन् आसीत्। कस्यचित् गृहस्य पुरतः गतवान्। गृहे सः दृष्टवान् तत्र काचित् पतिव्रता गृहस्य अन्तः अस्ति। पतिव्रता सद्गृहिणी अस्ति सा। तस्याः पतिः श्रान्तः सन् तस्याः अङ्के शिरः निधाय शयनं कृतवान् अस्ति। पुरतः तस्याः शिशुः क्रीडन् अस्ति। महाराजः दृष्टवान्, पश्यति, सन्तोषः अभवत् तस्य। किञ्चित् क्षणानन्तरं सः शिशुः उत्थाय क्रीडन् अग्रे गतवान्। पुरतः किमस्ति, पाकं कर्तुम् अग्निं ज्वालितवती आसीत् सा पत्नी। अग्नेः समीपं गतवान् शिशुः। तानि पतिव्रता अस्ति, सा चिन्तितवती उत्थाय गन्तव्यं शिशुं ग्रहीतुम् इति। किन्तु उत्थाय गच्छामि चेत् पत्युः निद्राभङ्गः भवेत्, पतिव्रताधर्मस्य विरोधः भवति। किं करणीयम् इति चिन्तयित्वा सा न उत्तिष्ठति एव। तत्रैव उपविश्य सा किं करोति इति चेत् भगवन्तम् अग्निं प्रार्थयते। भवान् मम पुत्रं रक्षतु इति पुत्रम् अग्निः रक्षति। तद् महाराजः पश्यति, कथम् इति दृष्टवान्। तस्य मनसि अत्यन्तं आश्चर्यं भवति। अनन्तरं सः तमेव प्रकरणं गत्वा स्वस्य आस्थाने अनन्तरं वदति समस्यारूपेण। समस्यायाः परिहारं कालिदासः करोति, कथमिति पश्यामः। अथ अन्यदा नाम अन्यस्मिन् समये। एकदा इति शब्दः श्रुतः अस्ति। एकदा तद्वेव अन्यदा नाम अन्यस्मिन् समये, अन्यस्मिन् दिने इत्यर्थः। अन्यदा भोजः राजा धारानगरे एकाकी विचरन्, एकाकी एव सः गच्छति। एकाकी सञ्चरन् कस्यचित् विप्रवरस्य गृहं गत्वा, कस्यचित् ब्राह्मणस्य गृहं गतवान्। गृहं गतवान् इत्युक्ते अन्तः न गतवान् सः, बहिः वातायनात् एव पश्यन् अस्ति। गृहं गत्वा काञ्चन पतिव्रतां स्वाङ्के शयानं भर्तारम् उद्वहन्तीम् अपश्यत्। सा भर्तारम् उद्वहन्ती, वहन्ती अस्ति। भर्ता कुत्र शयनं कृतवान् अस्ति? तस्याः अङ्के। तस्याः अङ्के शिरः संस्थाप्य सः शयानः अस्ति। तादृशं पतिं वहन्तीं पतिव्रतां सः राजा भोजः दृष्टवान्। उद्वहन्तीं, वहन्तीं, कं वहन्तीम् इति चेत् स्वाङ्के शयानं पतिं, स्वकीय अङ्के शयनं कुर्वन्तं पतिं वहन्तीं पतिव्रतां सः दृष्टवान्। भगिनी स्पष्टम् अभवत् वा? अनन्तरं ततः तस्याः शिशुः सुप्तोत्थितः। पुरतः तस्याः शिशुः शयनं कुर्वन् आसीत् पूर्वम्। इदानीं सः सुप्तोत्थितः। सुप्तश्च उत्थितश्च सुप्तोत्थितः। शयनं कृतवान् आसीत्, सः शिशुः इदानीम् उत्थितः अभवत्। सुप्तोत्थितः ज्वालायाः समीपम् आगच्छत्। पुरतः
अग्निः अस्ति, अग्नेः ज्वालायाः समीपं सः शिशुः आगतवान् आगच्छत्। इयं च पतिधर्मपरायणा स्वपतिं न उत्थापयामास। एषा अत्यन्तं पतिधर्मपरायणा अस्ति, पतिव्रता अस्ति, अतः सा पतिं न उत्थापयामास, न उत्थापितवती। इदानींतना चेत् एवं पत्युः शिरः क्षिप्त्वा उत्थाय गच्छेत् किल, सा किं कृतवती, सा न उत्थापयामास, न उत्थापितवती एव। ततः शिशुं च वह्नौ पतन्तं न गृह्णात्। शिशुः गत्वा अग्रे इदानीं पतति, पतन्नस्ति, अग्नौ पतन्तमपि शिशुं सा न अगृह्णात्, न गृहीतवती एव। राजा च आश्चर्यम् आलोक्य अतिष्ठत्। महाराजस्य अत्यन्तम् आश्चर्यमभवत्। किं भवति इति पश्यन् सः तथैव अतिष्ठत्, सः स्थितवान्। राजा च आश्चर्यम् आलोक्य अतिष्ठत्। ततः सा पतिधर्मपरायणा वैश्वानरं प्रार्थयत। तदनन्तरं सा पतिधर्मपरायणा पतिव्रता वैश्वानरम् अग्निं सा प्रार्थयत, प्रार्थितवती। यज्ञेश्वर त्वं सर्वकर्मसाक्षी सर्वधर्मान् जानासि। अग्निमेव वदन्ती अस्ति, भवान् सर्वेषां कर्मणां साक्षी। अग्निः यथा न जानाति तथा कोऽपि किमपि कर्तुं न शक्नोति। अतः त्वं सर्वकर्मसाक्षी, तथैव सर्वधर्मान् जानासि। पतिव्रता धर्मः कः, पत्युः धर्मः कः, एतान् सर्वानपि भवान् जानाति एव। मां पतिधर्मपराधीनां शिशुम् अगृह्णतीं च जानासि। अहमिदानीं पतिधर्मपरायणा अस्मि, तस्मात् कारणात् शिशुं न गृह्णामि। शिशुम् अगृह्णतीमपि भवान् जानाति एव। पतिधर्मपरायणां शिशुम् अगृह्णतीं च जानासि। ततः मदीयशिशुम् अनुगृह्य त्वं मादः। अतः भवता किं करणीयमिति चेत् मम शिशोः उपरि अनुग्रहं करोतु, कृपया दहनं मा करोतु। शिशुम् अनुगृह्य मा दह, भवान् मा दहतु इति प्रार्थनां कृतवती। ततः शिशुः यज्ञेश्वरं प्रविश्य, शिशुः अग्ने गतवान्, अग्रे गत्वा अग्निं प्रविष्टवान् एव सः। शिशुः यज्ञेश्वरं प्रविश्य तं च हस्तेन गृहीत्वा, अग्नेः ज्वालामपि हस्तेन एवं गृहीत्वा, अग्निं हस्तेन गृहीत्वा अर्धघटिकापर्यन्तं तत्रैव अतिष्ठत्। अर्धघटिका, ಗಳಿಗೆ इति शब्दः उच्यते कन्नडभाषायां, घटिका इति शब्दः संस्कृतशब्दः, तथा आगतः। अर्धघटिकापर्यन्तं शिशुः अग्निमध्येव अतिष्ठत्। अर्धघटिकापर्यन्तं तत्रैव अतिष्ठत्। सेकेण्ड् घटिका इति वदन्ति। पञ्चाङ्गं पश्यन्तु, इदानीं ग्रहणं कदा भवति, सूर्योदयात् एतद् घटिकायाम् इति वदन्ति। किञ्चित् सेकेण्ड्तः किञ्चित् अधिकमस्ति इति मन्ये। कालस्य काचित् गणना सम्यक् अहं न जानामि। समयस्य भेदः, घटिका इति वदन्ति। अनन्तरं तत्रैव अतिष्ठत्। नारोदीत्, रोदनमपि न कृतवान्। यदि अग्नेः स्पर्शः स्यात्, दाहः स्यात्, शिशुः निश्चयेन रुद्यात् एव, रोदनं कुर्यात् एव। किन्तु शिशुः न अरोदीत्, न रुदितवान्। प्रसन्नमुखश्च शिशुः, अत्यन्तं प्रीत्या हसन् सः, हसन्मुखः एव शिशुः आसीत्। सा च ध्यानारूढा अतिष्ठत्। सा ध्यानं कुर्वती अस्ति, पुनः पुनः अग्निं प्रार्थयमाना अस्ति। सा शिशुः अग्नौ क्रीडन् अस्ति। अनन्तरं ततः समुत्थिते भर्तरि, मध्ये भर्ता उत्थितवान्, जागरितः अभवत्।
ಭರ್ತರಿ ಸಮುತ್ಥಿತೆ ಸತಿ ಸಾ ಝಟಿತಿ ಶಿಶುಂ ಜಗ್ರಾಹ. ತದನಂತರಂ ವಿಳಂಬಂ ನ ಕೃತವತಿ. ಪತಿಃ ಜಾಗರಿತಃ ಅನಂತರಂ ತಮ್ ಉತ್ಥಾಪ್ಯ ಏಷಾ ಗತ್ವಾ ಶಿಶುಂ ಜಗ್ರಾಹ ಗೃಹೀತವತಿ. ಅನಂತರಂ ಶಿಶುಂ ಜಗ್ರಾಹ. ತಂಚ ಪರಧರ್ಮಮಾಲೋಕ್ಯ ವಿಸ್ಮಯಾವಿಷ್ಟಃ ನೃಪತಿಃ ಆಹ. ತಸ್ಯಾಹ ಪರಧರ್ಮಃ ಶ್ರೇಷ್ಠಧರ್ಮಸ್ಯ ಆಚರಣಂ ಕೃತವತಿ ಕಿಲ, ಅತಃ ಪರಧರ್ಮಮಾಲೋಕ್ಯ ವಿಸ್ಮಯಾವಿಷ್ಟಃ ಆಶ್ಚರ್ಯಚಕಿತಃ ರಾಜ ವಿಸ್ಮಯೇನ ಆವಿಷ್ಟಃ ನೃಪತಿಃ ಆಹ ವದತಿ. ಸಹ ಉಕ್ತವಾನ್, ಸ್ವಗತಂ ಉಕ್ತವಾನ್, ತಾನ್ನ ಉಕ್ತವಾನ್, ಅಹೋ ಮಮ ಸಮಂ ಭಾಗ್ಯಂ ಕಸ್ಯ ಅಸ್ತಿ, ಮಮ ಯಾದೃಶಂ ಭಾಗ್ಯಮಸ್ತಿ, ಏತಾದೃಶಂ ಭಾಗ್ಯಂ ಮತ್ಸದೃಶಂ ಭಾಗ್ಯಂ ಅನ್ಯಸ್ಯ ಕಸ್ಯ ಅಸ್ತಿ. ಯತ್ ಈದೃಶ್ಯಃ ಪುಣ್ಯಸ್ತ್ರಿಯಃ ಅಪಿ ಮನ್ನಗರೆ ವಸಂತಿ. ಏಷಾ ಕೀದೃಶಿ ನಾರಿ ಇತಿ ಚೇತ್ ಪುಣ್ಯಸ್ತ್ರೀ ಅಸ್ತಿ, ಅತ್ಯಂತಂ ಪತಿವ್ರತಾ ಅಸ್ತಿ. ಏತಾದೃಶ್ಯಃ ಪುಣ್ಯಸ್ತ್ರಿಯಃ ಮಮ ನಗರೆ ನಿವಸಂತಿ. ಯಸ್ಯ ನಗರೆ ಏತಾದೃಶ್ಯಃ ನಿವಸಂತಿ ಪತಿವ್ರತಾಃ ತಾದೃಶಸ್ಯ ಮಮ ಪುಣ್ಯಸ್ಯ ಸೀಮಾ ಏವ ನಾಸ್ತಿ. ಮತ್ಸದೃಶಃ ಪುಣ್ಯವಾನ್ ಅನ್ಯಃ ಕಃ ಅಸ್ತಿ. ಅನಂತರಂ ಯಸ್ಯ ಪುಣ್ಯಸ್ತ್ರಿಯೋಪಿ ಮನ್ನಗರೆ ವಸಂತಿ, ಮನ್ನಗರೆ ಮಮ ನಗರೆ ಮನ್ನಗರೆ ವಸಂತಿ ಇತಿ. ಅನಂತರಂ ಸಹ ಸಾಕ್ಷಾತ್ ತತಃ ರಾಜಭವನಂ ಪ್ರತಿ ಗತವಾನ್ ಇತಿ ಅವಗಂತವ್ಯಂ. ತತಃ ಪ್ರಾತಃ ಸಭಾಮಾಗತ್ಯ ಸಿಂಹಾಸನ ಉಪವಿಷ್ಟಃ, ಸಿಂಹಾಸನೆ ಉಪವಿಷ್ಟಃ. ಸ ಪ್ರಾತಃ ಕಾಲ ಅಭವತ್, ಸಭಾಮಾಗತವಾನ್, ಸಿಂಹಾಸನೆ ಉಪವಿಷ್ಟವಾನ್. ರಾಜ ಕಾಳಿದಾಸಂ ಪ್ರಾಹ, ಕಾಳಿದಾಸಂ ಉದ್ದಿಶ್ಯ ಸಹ ವದತಿ, ಸುಕವೇ ಮಹಾಶ್ಚರ್ಯಂ ಮಯಾ ಪೂರ್ವೇದ್ಯೂರಾತ್ರೌ ದೃಷ್ಟಮಸ್ತಿ. ಭೋಃ ಕವೇ ಕಾಳಿದಾಸ, ಪೂರ್ವೇದ್ಯುಃ ರಾತ್ರೌ, ಪೂರ್ವೇದ್ಯೂರಾತ್ರೌ ಇತ್ಯಸ್ತಿ. ಅಗ್ರೆ ರಕಾರः अस्ति चेत् दीर्घः भवति. ड्रलोपे पूर्वस्य दीर्घोणः इति एकं सूत्रमस्ति. अतः पूर्वेद्युः रात्रौ पूर्वेद्यूरात्रौ इति भवति. पूर्वेद्युः रात्रौ मया महाश्चर्यं किञ्चित् दृष्टं, महत् आश्चर्यं किञ्चित् मया दृष्टं. कदा? पूर्वेद्युः रात्रौ, नाम ह्यः रात्रौ मया अत्यन्तम् आश्चर्यकरं किञ्चित् दृष्टमस्ति इत्युक्त्वा राजा पठति. किं दृष्टम् इत्यादिकं किमपि न वर्णितवान्. मया रात्रौ किञ्चित् अत्याश्चर्यजनकं किञ्चित् प्रवृत्तं मया दृष्टमस्ति. तावदेव उक्त्वा सः इदानीं समस्यां वदति. समस्यापूरणम् इति संस्कृते अत्यन्तं विशिष्टमस्ति. श्लोके 4 पादाः भवन्ति. एकं पादं कथयति. तद् श्रुत्वा अन्येन विदुषा अन्ये 3 पादाः वक्तव्याः. श्लोकः समापनीयः. एतद् श्लोकपूरणं, समस्यापूरणम् इति कथ्यते. सः इदानीम् एकां समस्यां दत्तवान्. किमिति चेत् सः उक्तवान्, हुताशनश्चन्दनपङ्कशीतलः. एषा एका समस्या अस्ति. हुताशनः, हुताशनः नाम अग्निः. हुतम् अश्नाति इति हुताशनः. भवन्तः अग्नौ यस्य यस्य हवनं कुर्वन्ति तत्सर्वमपि सः खादति. हुतम् अश्नाति इति हुताशनः. हुताशनः शीतलः जातः, अग्निः शीतलः जातः. कथमिव इति चेत् चन्दनपङ्कवत्. चन्दनं गन्धः, श्रीगन्धस्य पेषणं कृत्वा जलसहितं पेषणं कुर्मः किल, तदा पङ्कः भवति, निर्मितः भवति. श्रीगन्धः किञ्चित् जलं च योजयामश्चेत् यः पङ्कः निर्मितः भवति. चन्दनपङ्कवत् हुताशनः शीतलः जातः. हुताशनः चन्दनपङ्कशीतलः अस्ति. एषा समस्या. एवं समस्यां राजा कालिदासस्य पुरतः निवेदितवान्. हुताशनश्चन्दनपङ्कशीतलः इति. कालिदासः ततः चरणत्रयं झटिति पठति. कालिदासः पूर्वस्मिन् दिने महाराजेन सह पृष्ठतः गत्वा न दृष्टवान्.
ತಥಾಪಿ ಸಹ ಅನುಕ್ಷಣಂ ಸಹ ನೂತನಂ ಸೃಷ್ಟ್ವಾ ಅನ್ಯ ಪಾದತ್ರಯಂ ಸಹ ಝಟಿತಿ ಪಠತಿ. ಕಥಂ ಪಠತಿ ಇತಿ ಚೇತ್ ಸುತಂ ಪತಂತಂ ಪ್ರಸಮೀಕ್ಷ್ಯ ಪಾವಕೆ ನ ಬೋಧಯಾಮಾಸ ಪತಿಂ ಪತಿವ್ರತ ತದಾ ಭವತ್ತತ್ಪತಿಭಕ್ತಿ ಗೌರವಾತ್ ಹುತಾಶನಶ್ಚಂದನ ಪಂಕಶೀತಲಃ. ಸಾಕ್ಷಾತ್ ಸ್ವೇನ ದೃಷ್ಟಮಿವ ಸಹ ಉಕ್ತವಾನ್. ಕಥಮಿತಿ ಚೇತ್ ಪಾವಕೆ ಪತಂತಂ ಸುತಂ ಪ್ರಸಮೀಕ್ಷ್ಯ ಅಪಿ. ಪಾವಕೆ ಪತಂತಂ ಅಗ್ನೌ ಪತಂತಂ ಪುತ್ರಂ ಶಿಶುಂ ಪ್ರಸಮೀಕ್ಷ್ಯ ಅವೇಕ್ಷ್ಯ ಸಮೀಕ್ಷ್ಯ ದೃಷ್ಟ್ವಾ ಅಪಿ ಪಾವಕೆ ಪತಂತಂ ಸುತಂ ಪ್ರಸಮೀಕ್ಷ್ಯ ಅಪಿ ಪತಿವ್ರತಾ ಪತಿಂ ನ ಬೋಧಯಾಮಾಸ. ಪತಿವ್ರತ ಸ್ವಸ್ಯ ಅಂಕೆ ಶಯನಂ ಕುರ್ವಂತಂ ಪತಿಂ ನ ಬೋಧಿತವತಿ ನ ಉತ್ಥಾಪಿತವತಿ ನ ಜಾಗರಿತವತಿ ನ ಬೋಧಯಾಮಾಸ ಪತಿಂ ಪತಿವ್ರತ. ತದಾ ತತ್ಪತಿಭಕ್ತಿ ಗೌರವಾತ್ ಹುತಾಶನಃ ಚಂದನ ಪಂಕಶೀತಲಃ ಅಭವತ್. ತದಾ ತತ್ಪತಿಭಕ್ತಿ ಗೌರವಾತ್ ತಸ್ಯಾಹ ಪತಿವ್ರತಾಯಾಹ ಪತಿಭಕ್ತೇಃ ವಿಷಯೇ ಗೌರವಃ ಅಸ್ತಿ. ತಸ್ಮಾತ್ ಕಾರಣಾತ್ ತತ್ ಪತಿಭಕ್ತಿ ಗೌರವಾತ್ ಹುತಾಶನಃ ಕೀದೃಶಃ ಭವತಿ ಇತಿ ಚೇತ್ ಚಂದನ ಪಂಕವತ್ ಸಹ ಶೀತಲಃ ಅಭವತ್. ಹುತಾಶನಶ್ಚಂದನ ಪಂಕಶೀತಲಃ. ಏವಂ ಕಾಳಿದಾಸಃ ಸಮಸ್ಯಾಪೂರ್ಣಂ ಕೃತವಾನ್. ಪಠಾಮಃ ಏಕವಾರಂ. ಸುತಂ ಪತಂತಂ ಪ್ರಸಮೀಕ್ಷ್ಯ ಪಾವಕೆ ನ ಬೋಧಯಾಮಾಸ ಪತಿಂ ಪತಿವ್ರತ ತದಾ ಭವತ್ತತ್ಪತಿಭಕ್ತಿ ಗೌರವಾತ್ ಹುತಾಶನಶ್ಚಂದನ ಪಂಕಶೀತಲಃ. ರಾಜಾ ಚ ಸ್ವಾಭಿಪ್ರಾಯಂ ಆಲೋಕ್ಯ ವಿಸ್ಮಿತಂ ಆಲಿಂಗ್ಯ ವಿಸ್ಮಿತಃ ತಂ ಆಲಿಂಗ್ಯ ಪಾದಯೋಃ ಪತತಿ ಸ್ಮ. ರಾಜ ತೋ ಸ್ವಾಭಿಪ್ರಾಯಂ ಆಲೋಕ್ಯ ಸಹ ಸ್ವಸ್ಯ ಯಃ ಅಭಿಪ್ರಾಯ ಆಸೀತ್ ತಮೇವ ಅಭಿಪ್ರಾಯಂ ಉಕ್ತವಾನ್ ಕಿಲ. ತಂ ಸ್ವಾಭಿಪ್ರಾಯಂ ಸಹ ಆಲೋಕ್ಯ ಜ್ಞಾತ್ವಾ ವಿಸ್ಮಿತಃ ಭೂತ್ವಾ ತಂ ಕಾಳಿದಾಸಂ ಆಲಿಂಗ್ಯ ಪಾದಯೋಃ ಪತತಿ. ಮಹಾರಾಜಸ್ಯ ಪುನಃ ಪುನಃ ಚಿಂತನಮಸ್ತಿ. ಕಾಳಿದಾಸಃ ಮಹಾನ್, ಏತಾದೃಶಃ ಮಮ ಆಸ್ಥಾನೆ ಅಸ್ತಿ ಇತ್ಯುಕ್ತೆ ಮಮ ಭಾಗ್ಯಂ ಇತಿ ಸಹ ಚಿಂತಯತಿ ಸ್ಮ. ಅತಃ ಪುನಃ ಪುನಃ ಸಹ ತಸ್ಯ ಪಾದಯೋಃ ಪತತಿ ಸ್ಮ. ಇದಾನೀಮಪಿ ಪಾದಯೋಃ ಪತಿತವಾನ್. ಏಕಾ ಕಥಾ ಸಮಾಪ್ತ. ಪುನಃ ಸಮಸ್ಯಾದ್ವಯಮಸ್ತಿ. ಅತೀವ ರಮಣೀಯಂ ಸಮಸ್ಯಾದ್ವಯಮಸ್ತಿ. ಅನ್ಯದಾ ಮೃಗಯಾ ಪರವಶೋ ರಾಜಾ ಅತ್ಯಂತಮಾರ್ತಃ ಕಸ್ಯಚಿತ್ ಸರೋವರಸ್ಯ ತೀರೆ ನಿಬಿಡಚ್ಛಾಯಸ್ಯ ಜಂಬೂವೃಕ್ಷಸ್ಯ ಮೂಲಂ ಉಪಾವಿಶತ್. ಕದಾಚಿತ್ ರಾಜ ಮೃಗಯಾ ಪರವಶಃ ಮೃಗಯಾಂ ಕರ್ತುಂ ಗತವಾನ್, ಆಖೇಟಂ ಕರ್ತುಂ ಗತವಾನ್. ಮೃಗಯಾಯಾಂ ಪರವಶಃ ಭೂತ್ವ ಕುತ್ರ ಗಚ್ಚನ್ನಸ್ಮಿ ಇತ್ಯಾದಿ ಅಜಾನನ್ ಅಗ್ರೆ ಅಗ್ರೆ ಗತವಾನ್. ಅತಃ ಮೃಗಯಾ ಪರವಶಃ ಭೂತ್ವಾ ರಾಜ ಅತ್ಯಂತಂ ಆರ್ತಃ ಭೂತ್ವಾ, ಅತ್ಯಂತಂ ಸಹ ಆರ್ತಃ ನಾಮ ಶ್ರಾಂತಃ ಭೂತ್ವಾ, ಅತ್ಯಂತಂ ಆರ್ತಃ ಭೂತ್ವಾ ಕಸ್ಯಚಿತ್ ಸರೋವರಸ್ಯ ತೀರೆ, ಸರೋವರ ಸಮೀಪಂ ಗತವಾನ್. ಸರೋವರಸ್ಯ ತೀರೆ ತತ್ರ ಕಶ್ಚನ ಜಂಬೂವೃಕ್ಷಃ अस्ति. जम्बूवृक्षः नाम अस्माकं सुजाता भगिन्याः गृहस्य पृष्ठभागे अस्ति जम्बूवृक्षः. ज्ञातुमिच्छन्ति चेत् गत्वा पश्यन्तु सर्वे. जम्बूवृक्षं दृष्टवान्. सः कीदृशः जम्बूवृक्षः इति चेत् निबिडच्छायः. स छाया अत्यधिका अस्ति. निबिडच्छायः जम्बूवृक्षः. निबिडा छाया यस्य सः निबिडच्छायः जम्बूवृक्षः.
तस्य निबिडच्छायस्य जम्बूवृक्षस्य मूलम् उपाविशत् नाम मूले उपविष्टवान् इति तात्पर्यं। गभीरा छाया अस्ति, अत्यधिका छाया अस्ति, घनच्छाया अस्ति। निबिडच्छायं जम्बूवृक्षं दृष्ट्वा तस्य मूलम् उपाविशत् नाम मूले उपाविशत् इति तात्पर्यं। तस्य मूले सः उपविष्टवान्। तत्र शयाने राज्ञी उपविष्टवान्, एवमेव किञ्चित् शयनमपि कृतवान्। राज्ञी शयाने सति जम्बोः उपरि बहुभिः कपिभिः जम्बूफलानि सर्वाणि अपि चालितानि। महाराजः तत्र शयनं कुर्वन् आसीत्, तदा बहवः कपयः आगतवन्तः। ते सर्वे वृक्षस्य उपरि आरोहणं कृतवन्तः। कपयः आरोहणं कुर्वन्ति चेत् किं कुर्वन्ति? सर्वं सञ्चालयन्ति। वृक्षस्य शाखाः सर्वाः सञ्चालिताः। तत्र राज्ञी शयाने सति, राजा यदा शयनं कुर्वन् आसीत् तदा जम्बोः उपरि, जम्बूवृक्षस्य उपरि, जम्बोः उपरि बहुभिः कपिभिः, एकः कपिः न बहवः कपयः, बहुभिः कपिभिः जम्बूफलानि सर्वाणि अपि चालितानि। वृक्षस्य शाखाः, फले शाखासु फलानि सन्ति, तानि सर्वाणि अपि फलानि इतस्ततः चालितानि। तानि सशब्दं पतितानि, तानि जम्बूफलानि पक्वानि सन्ति किल, तानि सर्वाणि शब्दसहितं जले पतितानि अभवन्। सशब्दं जले पतितानि पश्यन्, एतानि सर्वाणि पश्यन् सः घटिकामात्रं स्थित्वा, एकघटिकां यावत्, मुहूर्तं यावत् सः तत्र स्थितवान्। घटिकामात्रं स्थित्वा परिहृत्य श्रमपरिहारं कृत्वा, श्रमं परिहृत्य अनन्तरम् उत्थाय तुरङ्गमम् आरुह्य गतः। स मृगयां कर्तुम् अश्वमारुह्य आगतवान् आसीत्। इदानीं श्रान्तः सन् किञ्चित् कालमत्र विश्रान्तिं स्वीकृतवान्। तदनन्तरम् उत्थाय तुरङ्गमम् आरुह्य, अश्वम् आरुह्य सः ततः गतवान्। ततः सभायां राजा पूर्वानुभूत कपिचालित फलपतन रवम् अनुकुर्वन् समस्यावाह। तदनन्तरं राजा सभायां पूर्वं यत् अनुभूतवान्, पूर्वानुभूतमेदस्ति कपिचालित फलपतन रवं, कपयः चालयन्ति, कपिचालितानि फलानि तत्र पतन्ति, तदा कश्चन शब्दः भवति। इदानीं किमपि सरः अस्ति इति चिन्तयन्तु, सरसि भवन्तः एवमेकां शिलां एवं क्षिपन्ति चेत् कथं भवति? शब्दं करोति, इति करोति सा। अधिकं विवरणं पृच्छन्ति चेत् अर्चना भगिनी दर्शयेत् कदाचित् तं शब्दम्। अनन्तरम् एवं गुळु इति शब्दः उच्यते कन्नडभाषायाम्, अत्रापि अस्ति गुळु गुग्गुळु गुग्गुळु इति वदति, अग्रे अस्ति। तं शब्दम् अनुकुर्वन् सः अनन्तरं कपिचालित फलपतन रवम् अनुकुर्वन् समस्याम् आकृतवान्। का समस्या इति चेत् गुलु गुग्गुलु गुग्गुलु, सा एव शब्दः, गुलु गुग्गुलु गुग्गुलु इति शब्दः इति। एवम् एतां समस्याम् उक्तवान्, गुलु गुग्गुलु गुग्गुलु इति। अतः आहा कालिदासः, कालिदासः कम्प्यूटर् अस्ति सः, झटिति सः अनुक्षणं सः उक्तवान् किमिति चेत् जम्बूफलानि पक्वानि पतन्ति विमले जले। जम्बूफलानि पक्वानि पतन्ति विमले जले कपिकम्पितशाखाभ्यः गुलु गुग्गुलु गुग्गुलु। किं वदति चेत् पक्वानि जम्बूफलानि, अतिपक्वानि जम्बूफलानि विमले जले पतन्ति, स्वच्छे जले जम्बूफलानि पतन्ति। किमर्थम् इति चेत् कपिकम्पितशाखाभ्यः, शाखासु फलानि आसन्, इदानीं कपयः शाखाः चालितवन्तः, अतः कपिकम्पितशाखाभ्यः एतानि सर्वाणि फलानि अधः पतन्ति। कथं शब्दं कुर्वन्ति इति चेत् गुलु गुग्गुलु गुग्गुलु। अतः श्लोकं पुनः एकवारं पठामः।
ಜಂಬೂಫಲಾನಿ ಪಕ್ವಾನಿ ಪತಂತಿ ವಿಮಲೇ ಜಲೇ ಕಪಿಕಂಪಿತ ಶಾಖಾಭ್ಯೋ ಗುಲು ಗುಗ್ಗುಲು. ರಾಜ ತುಷ್ಟ ಆಹ, ಅತೀವ ಸಂತುಷ್ಟ ಭವತ್ ರಾಜ. ಸಹ ವದತಿ ಸುಖವೇ ಅದೃಷ್ಟಮಪಿ ಪರಹೃದಯಂ ಕಥಂ ಜಾನಾಸಿ. ಭವಾನ್ ತತ್ಸರ್ವಂ ನ ದೃಷ್ಟವಾನೇವ ಕಿಂತು ಅನ್ಯಸ್ಯ ಹೃದಯಂ ಮಮ ಹೃದಯಂ ಅದೃಷ್ಟಮಪಿ ಪರಹೃದಯಂ ಭವಾನ್ ಕಥಂ ಜಾನಾತಿ. ಸಾಕ್ಷಾತ್ ಶಾರದಾ ಅಸಿ. ಭವಾನ್ ಕಹ ಇತಿ ಚೇತ್ ಸಾಕ್ಷಾತ್ ದೇವಿ ಶಾರದಾ ಏವ. ಸಾಕ್ಷಾತ್ ಶಾರದಾ ಅಸಿ ಇತಿ ಮುಹುಹು ಮುಹುಹು ಪಾದಯೋಃ ಪತತಿ ಸ್ವ. ಪುನಃ ಪುನಃ ಏತಸ್ಯ ಪಾದಯೋಃ ಪತತಿ ಸ್ಮ. ಕः ಪ್ರಶ್ನः भगिनी? किं चिन्तयन्ती अस्ति? आमामां भवतः विनम्रः अस्ति. अस्यां कथायां तु अत्यन्तं विनम्रः एव अस्ति. भवान् कथं जानाति? ओ भवान् कथं जानाति इति वा? भवती एवं चिन्तयन्ति, अत्र पश्यन्ति भवति चेत् किमपि चिन्तयति इत्यर्थः. पुनः पुनः सः एव शब्दः मुहुर्मुहुः. समीचीनम्. उक्तवान् किल, एषा सम्पूर्णा तु कल्पिता कथा अस्ति. इदानीं तथैव प्रवृत्तं तत्सर्वं दृष्ट्वा उक्तवान् इति न, किन्तु एतदस्ति. इदानीमपि तादृशाः कवयः सन्ति. भवन्तः एकां समस्यां यच्छन्ति चेत् निमेषाभ्यन्तरे तस्य उत्तरं तु वदन्ति. तदेव दृष्ट्वा न वदेयुः. इदानीं कर्णाटके शतावधानी गणेशः इति मम मित्रम् अस्ति. भवन्तः एकां समस्यां वदन्तु, एकनिमेषाभ्यन्तरे तस्य उत्तरं वदति. सः श्लोकं विरचय्य क्षिपति. अस्माभिः सङ्ग्रहणं करणीयं. तादृशाः समर्थाः बहवः अपि सन्ति. गणेशमहोदय तद् कन्नडभाषायां कदाचित् तद् अष्टावधान इति कार्यक्रमं करोति. शतावधानमपि कुर्वन्ति. कश्चन शतावधानी अष्टावधानी सः एवम् अवधानकार्यं कुर्वन् आसीत्. तत्र कमपि विषयम् अवलम्ब्य केनचिदपि छन्दसा श्लोकः रचनीयः, तथा समस्यां यच्छन्ति. तद् कन्नडभाषायामपि भवति, संस्कृतेनापि भवति. कन्नडभाषायां कदाचित् एकां समस्याम् एषः उक्तवान्. अहं चतुरः शब्दान् ददामि. तान् चतुरः शब्दान् स्वीकृत्य ईश्वरस्य विषये एकः श्लोकः, एकचित् पद्यं रचनीयम् इति. शब्दाः के इति चेत् साम्बार्, चट्नी, इड्ली, वडा. एते चत्वारः शब्दाः सन्ति. श्लोकः रचनीयः इति. झटिति निमेषाभ्यन्तरे सः मनसि चिन्तनं कृत्वा उक्तवानेव. सः किम् उक्तवान् इति चेत् कन्नडभाषायाम् अस्ति, साम्बारुद्र इत्युक्ते भगवतः ईश्वरस्य सम्बोधनं साम्ब इति. किञ्चित् दीर्घ शङ्करा इति वयं वदामः. साम्बारुद्र किम् आगतम् इदानीं साम्बारु आगतमस्ति. साम्बारुद्र. अनन्तरं सः चटचटनिटिलाक्ष. सः निटिलाक्षः अस्ति. तस्य नेत्रं किमस्ति, कीदृशं चटचट इति अग्निः तत्र बहिरागच्छति. अतः चटचटनिटिलाक्ष, चटनी आगतं. साम्बारुद्र चटचटनिटिलाक्ष. अनन्तरं ಎಲ್ಲೆಲ್ಲಿಯೂ ನೀನಿರುವಡೆ. ಭವಾನ್ ಯದಾ ಸರ್ವತ್ರಾಪಿ ಅಸ್ತಿ ಎಲ್ಲೆಲ್ಲಿಯೂ ನೀನಿರುವಡೆ ನಾ ಕಾಲೆಲ್ಲಿಡ್ಲಿ. तस्य संशयः भवति. सर्वत्र यदा भवान् भवति अहं कुत्र मम पादं स्थापयामि. तद् कन्नडभाषायाम् इडली नाम स्थापयामि इत्यर्थः भवति. अहं कुत्र पादौ स्थापयामि. ಎಲ್ಲೆಲ್ಲಿಯೂ ನೀನಿರುವಡೆ ನಾ ಕಾಲೆಲ್ಲಿಡ್ಲಿ इति सः समस्या पूर्णं कृतवान्. पश्यन्तु, साम्बारु, चट्नी, इड्ली, वडे इति शब्दमपि योजयित्वा ईश्वरविषये स्तोत्रं रचितवान्. एतद् बहुवर्षपूर्वम् अभवत्. एषः एकः शतावधानी अवधानी एतद् कृतवान्. इदानीमपि सः अस्ति. तादृशाः अन्येपि सन्ति, बहवः कुर्वन्ति. अतः बुद्धेः पराकाष्ठा तादृशं भवति.
संस्कृते तु एतादृशम् अत्यद्भुतमस्ति. द्विसन्धानकाव्यानि इति भवन्ति. एकं काव्यं द्विसन्धानकाव्यम् इत्यस्ति. राघव यादवीयम् इति एकं काव्यमस्ति. तत् काव्यम् एकं श्लोकम् आरम्भतः अग्रे पठन्ति चेत् तत् राघस्य श्रीरामस्य विषये भवति. समाप्तितः पुनः उल्टा पठन्ति चेत् कृष्णस्य विषये भवति. समानः श्लोकः. तद् द्विसन्धानकाव्यम् इति वदन्ति. तादृशं काव्यमस्ति. द्विसन्धानकाव्यं विलोमकाव्यम् इति नाम स्यात् कदाचित्. एवम् एतादृश बहु वैशिष्ट्यानि भवन्ति संस्कृते. अतः इदानीं प्रकृतम् अनुसरामः. इदानीं मह्यं पुनः समस्यां न यच्छन्तु. अहं समस्यापूरणं कर्तुं न शक्नोमि. शतावधानि आनेतव्यः भवति इदानीं तु. अस्तु, सः इदानीं झटिति उक्तवान् स्यात्. अतः एव भोजः सन्तोषेण मुहुः मुहुः तस्य पादयोः पतति स्म. अग्रे पुनः एकमस्ति तादृशं. कदाचित् राजाभिषेके मदनशरपीडितायाः मदिराक्ष्याः करतलगलितः हेमकलशः सोपानपङ्क्तिषु रटन्नेव पपात. कदाचित् तस्य भोजराजस्य राजाभिषेकः प्रवर्तते स्म. राजाभिषेकः नाम अभिषेकस्य वार्षिकोत्सवः इति चिन्तयामः. एकवर्षानन्तरं वा वर्षद्वयानन्तरं वा राजाभिषेकः प्रचलति स्म. तदा काचित् मदिराक्षी अस्ति. सुन्दरी इति तात्पर्यं. मदिराक्षी काचिदस्ति. सा मार्गेण गच्छन्ती आसीत्. सा मदनशरपीडिता अस्ति. मन्मथबाणपीडिता अस्ति. तन्नाम सा इदानीं कुत्र गच्छामि कथं गच्छामि इति चिन्तयन्ती नास्ति. अन्यस्मिन् स्वप्नलोके विहरन्ती इव अस्ति सा. तादृशी मदनशरपीडितायाः मदिराक्ष्याः सा जलम् आनेतुं नदीं गतवती. नदी कुत्र अस्ति? किञ्चित् अधः अस्ति. सोपानानि अवतीर्य गतवती आसीत्. हेमकलशं स्वीकृत्य गतवती आसीत्. सुवर्णकुम्भं स्वीकृत्य गतवती आसीत्. अधः गत्वा सा जलं स्वीकृत्य उपरि आगच्छन्ती अस्ति. तदा तस्याः हस्तात् सः हेमकलशः पपात. सोपानपङ्क्तिषु, सोपानपङ्क्तिः अस्ति. सोपानपङ्क्तिषु सः कलशः रटन्नेव, शब्दं कुर्वन्नेव पपात. शब्दं कुर्वन्नेव पपात. ततो राजा सर्वं पश्यति. अत्र आगत्य पुनः समस्यां वदति. राजा ततो सभायामागत्य कालिदासं प्राह, सुकवे एनां समस्यां पूरय. सः शब्दं श्रुतवान्. सः हेमकलशः पतति स्म. कथं पतति स्म इति चेत् टटं टटटं टटटम् इति शब्दम् अकरोत्. सः श्रुत्वा इदानीं समस्यां वदति. टटं टटं टं टटटं टटण्टम् इति समस्या. एवं समस्याम् उक्तवान्. तदा कालिदासः प्राह, झटिति उक्तवान् सः. राजाभिषेके मदविह्वलायाः हस्ताच्युतो हेमघटो युवत्याः सोपानमार्गे प्रकरोति शब्दम् टटं टटं टं टटटं टटं टम्. अर्थः स्पष्टः एव अस्ति. राजाभिषेके, महाराजस्य अभिषेककाले मदविह्वलायाः, मदेन सा विह्वला अस्ति. इत्युक्ते अस्मिन् लोके नास्ति इति उक्तवान् किल. मदविह्वलायाः युवत्याः हस्तात् च्युतः हेमघटः, सुवर्णकुम्भः अस्ति सः. सोपानमार्गे शब्दं प्रकरोति. तस्य घटस्य शब्दः कथमस्ति इति चेत् टटं टटं टं टटटं टटण्टम् इति शब्दः अस्ति. स्पष्टमभवत् किल. पठामः एकवारं. राजाभिषेके मदविह्वलायाः हस्ताच्युतो हेमघटो युवत्याः सोपानमार्गे प्रकरोति शब्दम् टटं टटण्टं टटटं टटण्टम्.
तद् तथैव वक्तव्यं, श्लोकस्य छन्दः अस्ति तथैव, अन्यथा न वक्तव्यम्। अनन्तरं तदा राजा स्वाभिप्रायं ज्ञात्वा अक्षरलक्षं ददौ। स्वस्य अभिप्रायं ज्ञात्वा सः प्रत्येकम् अक्षराय 1,00,000 सुवर्णानि तस्मै दत्तवान्। एतादृशाः चमत्कारपूर्णाः श्लोकाः भवन्ति। मम श्वशुरस्य ग्रामे तादृशस्थानेषु बहुत्र मध्याह्ने भोजने विशेषकार्यक्रमेषु भोजने यदा उपविशन्ति भोजनसमाप्तिसमये श्लोकान् वदन्तु इति वदन्ति। तदा केचन चित्रविचित्रान् श्लोकान् वदन्ति। तदा सर्वे एतादृशश्लोकान् वदन्ति चेत् सर्वे आश्चर्येण पश्यन्ति। अतः बालान् पाठयन्ति एतादृशान् श्लोकान् वदन्ति चेत् चमत्कारः अधिकः भवति इति पाठयितुम् अर्हन्ति। अग्रे पुनः एका कथा। अन्यदा सिंहासनमलङ्कुर्वाणे श्रीभोजे कश्चिच्चोरः आरक्षकैः राजनिकटं नीतः। इदानीं समस्यापूर्णं नास्ति। पुनः कदाचित् अन्यदा अन्यस्मिन् दिने सिंहासनम् अलङ्कुर्वाणे श्रीभोजे, महाराजः भोजः यदा सिंहासनम् अलङ्कुर्वन् आसीत् तदा कश्चित् चोरः आरक्षकैः गृहीतः। आरक्षक इति वदन्ति किल, पोलीस् इत्यर्थे इतः आगतः शब्दः। आरक्षकैः गृहीतः कश्चन चोरः राजनिकटं नीतः। महाराजस्य समीपं कश्चन चोरः आनीतः अभवत्। राजा तं दृष्ट्वा कोऽयम् इति अपृच्छत्। राजा तं दृष्टवान्, एषः कः, कः अयं, कोऽयम् इति अपृच्छत्। तदा रक्षकः प्राह, रक्षकः अस्ति किल, सः रक्षकः उक्तवान्, देवा अनेन कुम्भिलकेन कस्मिंश्चित् वेश्यागृहे खातपातमार्गेण द्रव्याणि अपहृतानि। अयं कुम्भिलकः अस्ति। कुम्भिलकः चोरः इत्यर्थे एव, तर्जनशब्दः एकः। अनेन कुम्भिलकेन चोरेण कस्मिंश्चित् वेश्यागृहे, काचित् वेश्या अस्ति, दुश्चारित्र्या काचिदस्ति, तस्याः वेश्यायाः गृहे खातपातमार्गेण, खातपातमार्गः नाम मार्गस्यापि खननं करोति, सुरङ्गमार्गनिर्माणं कुर्वन्ति इति वदन्ति। किं वक्तव्यं? अंडर् मार्गं कल्पयन्ति, मार्गं खननं कृत्वा कृत्वा कश्चन शब्दः अस्ति, किमपि टनल् किमपि कृत्वा खातपातमार्गः इति वदन्ति। तादृशमार्गेण खातपातमार्गेण द्रव्याणि अपहृतानि। सा तथा खननं कृत्वा मार्गं कल्पयित्वा द्रव्याणि अपहृत्य धावन्नासीत्, तावता गृहीतः। अनेन द्रव्याणि अपहृतानि इति। तदा राजा प्राह, तर्हि अयं दण्डनीयः, अस्य दण्डनं तु करणीयमेव इति। तदा भुक्कुण्डो नाम चोरः प्राह, तस्य चोरस्य एकं नाम आसीत्। किं नाम इति चेत् भुक्कुण्डः इति तस्य नाम। पृष्टवान् भवतः नाम किम् इति, स उक्तवान् मम नाम भुक्कुण्डः इति। राजा प्रायतः तस्य मरणदण्डनमेव आदिष्टवान्। तदा भुक्कुण्डः वदति, महाराजा किञ्चित् निवेदनीयमस्ति इति वदति। किं वदति सः इति चेत्, ततः भुक्कुण्डः नाम चोरः प्राह, सः वदति अहं किञ्चित् अकार्यं कृतवान्, तदर्थं भवान् इदानीं किं करोति, मह्यं मृत्युदण्डं ददाति। अहं मृतः भविष्यामि एव, सत्यं समीचीनम्, अङ्गीकरोमि, किन्तु इदानीं जानातु भवान् किमस्ति इति चेत्, भट्टिर्नष्टो भारवीयोऽपि नष्टो, भिक्षुर्नष्टो भीमसेनोऽपि नष्टः, भुक्कुण्डोऽहं भूपतिस्त्वं हि राजन्, भब्बा पङ्क्तौ अन्धकः सन्निविष्टः। पुनः वदामि, किमिति चेत् आरम्भे भट्टिः नष्टः। भट्टिः इति कश्चन आसीत्। भट्टिः इति एकः महान् वैयाकरणः संस्कृतपण्डितः अपि आसीत्। भट्टिकाव्यं रावणवधः इति एकं काव्यमस्ति।
तस्य लेखकः भट्टिः अपि स्यात् अथवा विक्रमादित्य भट्टिविक्रमादित्यकथाः इति वदन्ति। विक्रमादित्यस्य मन्त्री भट्टिः इति आसीत्। सः भट्टिः अपि नष्टः अभवत्। इदानीं यदा अक्षराणाम् अभ्यासं कुर्मः, बालाः अक्षराभ्यासं यदा कुर्वन्ति, गृहेषु पाठनं भवति। अ आ इ लिखतु, स्वराक्षरान् लिखन्ति, स्वराक्षराणि अ आ इ ई उ ऊ ऋ ऋ ए ए ओ ओ औ अम् अः इति लिखन्ति। अनन्तरं क ख ग घ ङ लिखन्ति। तेषां सर्वेषां सर्व अक्षराणां क का कि की कु कु इति लेखनस्य एकः अभ्यासः अस्ति। तत्र कन्नडभाषायां तद् कथ्यते काके तलगोट्टु का, काकिळि का, काकोम्बु कु, काकों दीर्घ कु इति प्रत्येकमपि कथनमस्ति। तथा तद्विनापि सर्वेषां व्यञ्जनानां तथा कथनमस्ति। का का की कु कु कृ कृ के को कौ कं कः इति ककारस्य। गकारस्य तथैव उक्तं गा गा गी गी गु गु इति वक्तव्यं। तद् काकावली, गागावली, बब्बावली इति। इदानीं बकारस्य बब्बावलिः अथवा बब्बापङ्क्तिः इत्यस्ति। इदानीं बब्बापङ्क्तिं चिन्तयामः चेत् प्रथमं भा, अनन्तरं भा, अनन्तरं भि, अनन्तरं भी, अनन्तरं भू, अनन्तरं भू इति भवति। इदानीं शृणोतु, भट्टिः नष्टः। भट्टिः इत्येकः अस्ति, तस्य नाम्नः आरम्भः केन वर्णेन भवति? भकारतः भवति। भकारतः यस्य नाम्नः आरम्भः आसीत् सः भट्टिः नष्टः, भट्टिर्नष्टः। अनन्तरं भारवीयोऽपि नष्टः। किरातार्जुनीं यः भारवीः रचितवान् तस्य पुत्रः भारवीयः इति चिन्तयामः। स भा इति तस्य नाम्नः आरम्भः कुतः भवति? भारवीयः। भारवीयोऽपि नष्टः। भारवेः पुत्रः भारवीयः इति चिन्तनीयं। भट्टिः नष्टः, भारवीयः नष्टः। अनन्तरं भिक्षुः नष्टः। कश्चन भिक्षुः आसीत्। भिक्षुः इति आरम्भः कथं भवति? भि, अतः भिक्षुः नष्टः। अनन्तरं भीमसेनः, भी अस्ति, भीमसेनः अपि नष्टः। भा भा भी अभवत्। इदानीं भवान् एतस्य बुक्कुण्डस्य मारणं कुर्वन्तु इति आदिष्टवान् अस्ति। बुक्कुण्डः बुक्कुण्डोऽहं नष्टः भविष्यामि, एतद् अङ्गीकरोमि, अहं नष्टः भविष्यामि। नेक्स्ट् क्रमः कस्य अस्ति इति चेत् भूपतिः त्वं। बुक्कुण्डोऽहं भूपतिः त्वं हि राजन्। किमर्थमिति चेत् भब्बापङ्क्तिः अस्ति किल, तस्यां पङ्क्तौ इदानीम् अन्तकः प्रविष्टः अस्ति। अन्तकः नाम यमः प्रविष्टः अस्ति। अतः भब्बापङ्क्तौ ये सन्ति तेषां सर्वेषां क्रमशः मरणं भविष्यति एव। भट्टिः नष्टः, भारवीः नष्टः, भिक्षुः नष्टः, भीमसेनः नष्टः। इदानीं भिक्षुः न, बुक्कुण्डः अहं नष्टः भविष्यामि। अनन्तरं नेक्स्ट् चान्स् भवतः एव। भूपतिः त्वं हि राजन्। किमर्थमिति चेत् भब्बापङ्क्तौ अन्तकः सन्निविष्टः। महाराजः सन्तोषेण तम् अनन्तरं त्यजति इत्यस्ति। श्लोकमेकवारं पठामः। भट्टिर्नष्टो अर्थः कोऽपि नास्ति, तस्य नाम भुक्कुण्डः। भट्टिर्नष्टो भारवीयोऽपि नष्टो, भिक्षुर्नष्टो भीमसेनोऽपि नष्टः, भुक्कुण्डोऽहं भूपतिस्त्वं हि राजन्। बब्बापङ्क्तौ अन्तकः सन्निविष्टः। तदा राजा प्राह, भो भुक्कुण्ड गच्छ गच्छ यथेच्छं विहर। तस्य सन्तोषः अभवत्, भयमपि अभवत्, नेक्स्ट् मम मरणं भविष्यति। अतः सन्तोषेण गच्छ गच्छ यथेच्छं विहर इति तं प्रेषितवान्। एवम् अनेकाः कथाः सन्ति। इतः परम् अन्तिमा कथा अस्ति। तदा
ಕದಾಚಿತ್ ಭೋಜರಾಜ ಕಾಳಿದಾಸಂ ಪ್ರತಿ ಪ್ರಾಹ. ಕದಾಚಿತ್ ರಾಜ ಕಾಳಿದಾಸಂ ಉದ್ದೇಶ್ಯ ಉಕ್ತವಾನ್, ಸುಕವೇ ತ್ವಮಸ್ಮಾಕಂ ಚರಮಗ್ರಂಥಂ ಪಠ. ಚರಮಗ್ರಂಥಃ ನಾಮ ಅಂತಿಮಂ ವಚನಂ. ಯದಾ ಕಶ್ಚನ ಮೃತಃ ಭವತಿ ಅಥವಾ ಯದ್ ಶ್ರುತ್ವಾ ಅನುಕ್ಷಣಂ ಮೃತಃ ಭವಿಷ್ಯತಿ, ಅಂತೆ ಯದ್ ವಚನಂ ಶೃಣೋತಿ ತದ್ ಅಂತಿಮಂ ವಚನಂ. ಅತಃ ಮಮ ಚರಮಗ್ರಂಥಂ ಮದ್ವಿಷಯಕಂ ಚರಮಂ ಅಂತಿಮಂ ಗ್ರಂಥಂ ಅಂತಿಮಂ ಶ್ಲೋಕಂ ತಾದೃಶಂ ವದತು ಇತಿ ವದತಿ. ಕಾಳಿದಾಸಃ ವದೇತ್ವಾ? ವದತಿ ಚೇತ್ ಕಿಂ ಭವತಿ? ಅಂತಿಮಂ ವಚನಂ ಚೇತ್ ತತ್ ಶ್ರುತ್ವಾ ಸಹ ರಾಜ ಮ್ರಿಯತೆ. किन्तु एतस्य चापलं यदा मृतः भविष्यामि तदा एषः किं वदेत्? किमपि श्रोतव्यमिति इच्छा भवति किल, मरणसमये अन्तिमसमये किमपि वक्तव्यमेव. अतः चरमग्रन्थं पठ इति सः उक्तवान्. ततः क्रुद्धः राजानं विनिन्द्य कालिदासः क्षणेन तं देशं त्यक्त्वा विलासवत्या सह एकशिलानगरं प्राप. तदा कालिदासः क्रुद्धः अभवत्, कुपितः अभवत्. चरमग्रन्थं वदामि चेत् महाराजः मृतः भवेत्. अतः सः क्रुद्धः भूत्वा राजानं विनिन्द्य, भवतः बुद्धिः नास्ति किमर्थम् एवं वदति, एवं सर्वं विनिन्द्य क्षणेन एव तं देशमेव त्यक्तवान्. तस्य एका सखी आसीत्, विलासवती इति तस्य सखी. सख्या सह एकशिलानगरं प्राप. दूरे एकं नगरमासीत्, तस्य नगरस्य नाम एकशिलानगरम् इति. अतः सः एकशिलानगरं प्राप्तवान्. ततः कालिदासवियोगेन शोकाकुलः तं कालिदासं मृगयितुं राजा कापालिकवेषं धृत्वा क्रमेण एकशिलानगरं प्राप. एतादृशः कविः राज्यं त्यक्त्वा गतवान् चेत् महाराजस्य दुःखं भवति वा न वा? अत्यन्तं दुःखमभवत्. अतः सः कालिदासवियोगेन शोकाकुलः अभवत्, शोकपीडितः अभवत्. सः कालिदासं मृगयितुम् अन्वेष्टुं, कालिदासस्य अन्वेषणं कर्तुं सः कापालिकवेषं धृतवान्. महाराजः तेनैव वेषेण न गतवान्, कापालिकस्य वेषं धृत्वा, कापालिकवेषं धृत्वा क्रमेण नाम सर्वत्र गत्वा विचारयन् क्रमेण सः एकशिलानगरं प्राप्तवान्. ततः कालिदासः योगिनं दृष्ट्वा तं सामपूर्वं पप्रच्छ. कालिदासः तत्र मिलितः एव, किन्तु एषः कापालिकवेषं धृतवान् अस्ति. कालिदासः तं दृष्टवान्, तथापि भोजराजः इति न ज्ञातवान्. अतः सः योगिनं दृष्ट्वा, कापालिकं योगिनं दृष्ट्वा सामपूर्वम्, अत्यन्तं सामदानभेद इत्यस्ति किल, अत्यन्तं सावधानेन सान्त्वनपूर्वकं सः पृष्टवान्. योगिन् कुत्र तेस्ति स्थितिः? स्थितिः नाम वासः. तव स्थितिः, तव आवासः कुत्र अस्ति, कुत्र अस्ति ते स्थितिः इति. योगी वदति, सुकवे अस्माकं धारानगरे वसतिः. सः उक्तवान् अस्माकं वसतिः कुत्र इति चेत् धारानगरे. धारानगरं नाम भोजराजस्य राजधानी अस्ति, धारानगरे वसतिः इति उक्तवान्. ततः कविराः तत्र भोजः कुशली किम्? भोजराजस्य विषये महती प्रीतिरस्ति किल, अतः पृष्टवान् भोजराजः कुशली किम् इति. ततो योगी प्राह, किं मया च वक्तव्यं, मयापि वक्तव्यं वा, किं वदामि स उक्तवान्. ततः कविराः तत्र अतिशयवार्ता अस्ति चेत् सत्यं कथय. स उक्तवान् किल, किं वदामि इत्युक्तवान्. तर्हि अतिशयवार्ता, विशिष्टा काचित् वार्ता स्यादेव. यदि अतिशयवार्ता अस्ति तर्हि अवश्यं कथय, यदि अतिशयवार्ता अस्ति तर्हि सत्यं कथय इति. तदा योगी प्राह, भोजो दिवङ्गतः. महाराजः भोजः दिवङ्गतः अस्ति स उक्तवान्. ततः कविः भूमौ निपत्य प्रलपति. अनुक्षणं कालिदासः भूमौ पतितवान्, प्रलापं कर्तुम् आरब्धवान्. देव त्वां विना अस्माकं क्षणमपि भूमौ न स्थितिः. त्वां विना, भवन्तं विना,
ಭೂಲೋಕೆ ಅಸ್ಮಾಕಂ ಕ್ಷಣಮಪಿ ಸ್ಥಿತಿಃ ಆವಾಸಃ ಭವಿತುಂ ನಾರ್ಹತಿ ಏವ ಅತಃ ತ್ವತ್ಸಮೀಪಂ ಆಗಚ್ಛಾಮಿ ಅಹಮಪಿ ಭವತಃ ಸಮೀಪಂ ಆಗಚ್ಛಾಮಿ ಏವ ಇತಿ ಕಾಳಿದಾಸಃ ಬಹುಶಃ ವಿಲಪ್ಯ ಚರಮಶ್ಲೋಕಂ ಕೃತವಾನ್. ಇದಾनीं सः मृतः अस्ति, राजा मृतः अस्ति इति वार्ता अस्ति. मृतस्य विषये चरमश्लोकस्य कथनं युज्यते. तदर्थं सः चरमं श्लोकं कृत्वा उक्तवान् एव. अद्य धारा निराधारा निरालम्बा सरस्वती पंडिताः खण्डिताः सर्वे भोजराजे दिवङ्गते. भोजराजः दिवङ्गतः इत्यस्ति चेत् भोजराजे दिवङ्गते सति अद्य धारा निराधारा जाता. धारा नगरी अस्ति, तस्याः नगर्याः एतावत्पर्यन्तम् आधारः आसीत्. इदानीम् आधारः एव नास्ति, तादृशी निराधारा जाता धारा. अद्य धारा निराधारा जाता. निरालम्बा सरस्वती. सरस्वत्याः एकम् आलम्बनमासीत् भोजराजः. भोजराजः मृतः चेत् सरस्वती इदानीं निरालम्बा जाता, आलम्बनरहिता जाता. कुत्र आलम्बनं कुर्यात् सा? अतः निरालम्बा सरस्वती. पंडिताः सर्वेपि खण्डिताः अभवन्. पंडिताः एतावत्पर्यन्तं बहु प्रतिदिनम् अक्षरलक्षं प्राप्नुवन्ति स्म किल पंडिताः सर्वे. इदानीं ते सर्वेपि पंडिताः खण्डिताः कर्तिताः अभवन्. पंडितानां प्राणाः न भवन्ति इतः परं. पंडिताः खण्डिताः सर्वे. कदा इति चेत् भोजराजे दिवङ्गते इति चरमश्लोकं सः उच्चारितवान् एव. एवं यदा कविना चरमश्लोकः उक्तः तदैव सः योगी भूतले विसंज्ञः पपात. यदि चरमश्लोकं वदन्ति तस्य श्रवणेन यस्य विषये चरमश्लोकः उच्यते सः अन्तिमक्षणे पतति एव. अतः इदानीं सः योगी चरमश्लोकः उक्तः तदा एव सः योगी भूतले विसंज्ञः पपात. तस्य संज्ञा गता एव अभवत्. विसंज्ञः भूत्वा सः भूमौ पतितवान्. विसंज्ञः नाम संज्ञागत अनकान्शियस् भूत्वा स विसंज्ञः भूत्वा सः पतितवान् एव. मूर्छितः जातः, मूर्छां प्राप्तवान्. ततः कालिदासः तथाविधं तम् अवलोक्य अयं भोजः एव इति निश्चित्य तस्य भोजराजः दिवङ्गतः इति वार्तां श्रुत्वा सः पतितवान् इत्युक्ते चरमगीतं श्रुत्वा सः मृतः इत्युक्ते सः एव भोजः स्यात् इति चिन्तयित्वा प्रायः समीपतः दृष्टवान्. वेशभूषादिकं दृष्ट्वा सः ज्ञातवान् स्यात् अनन्तरम्. अतः तथाविधं तम् अवलोक्य अयं भोजः एव इति निश्चित्य अहः महाराज तत्र भवता अहं वञ्चितः. तत्र भवता नाम पूज्येन भवता अहं वञ्चितः अभवम्. तत्र भवता अहं वञ्चितः अस्मि इति अभिधाय झटिति तं श्लोकं प्रकारान्तरेण पपाठ. झटिति सः अनुक्षणमेव तस्मिन् श्लोके किञ्चित् परिवर्तनं कृत्वा प्रकारान्तरेण सः पपाठ. कथं पठितवान् इति चेत् अद्य धारा सदा धारा सदालम्बा सरस्वती पंडिता मंडिता सर्वे भोजराजे भुवं गते. भोजराजः दिवङ्गतः नास्ति, भोजराजः भुवङ्गतः अस्ति. भोजराजे भुवं गते भूमिम् आगते सति किं भवति इति चेत् अद्य धारा सदा धारा सदा आधारसहिता अभवत् धारा नगरी. अद्य धारा सदा धारा. तथैव सदालम्बा सरस्वती. निरालम्बा आसीत्, इदानीं सरस्वती सदा आलम्बनसहिता अभवत्. सदालम्बा सरस्वती. पंडिताः मंडिताः सर्वे. इदानीं पंडिताः सर्वेपि सत्कृताः अलङ्कृताः जाताः भवन्. इदानीं यतः भोजराजः अस्ति चेत् पंडितानां सर्वेषां सर्वदा अपि अलङ्कारः एव.
ಮಂಡನಮೇವ ಗೌರವಂ ಭವತ್ಯೇವ ಅತಃ ಪಂಡಿತಾಃ ಸರ್ವೇ ಭೋಜರಾಜೇ ಭುವಂ ಗತೆ ಇತಿ ಕಿಂಚಿತ್ ಶ್ಲೋಕ ಪರಿವರ್ತನಂ ಕೃತ್ವಾ ಸ ಉಕ್ತವಾನ್. ತತೋ ಭೋಜಃ ಉತ್ಥಾಯ ಇತಿ ಅವಗಂತವ್ಯಂ ತಮಾಲಿಂಗ್ಯ ಪ್ರಣಮ್ಯ ಧಾರಾನಗರಂ ಪ್ರತಿ ಯಯೌ. ಸ ಆಲಿಂಗನಂ ಕೃತ್ವಾ ಪ್ರಣಾಮಂ ಕೃತ್ವಾ ತೇನ ಸಹ ಧಾರಾನಗರಂ ಪ್ರತಿ ಗತವಾನ್ ಇತಿ ಶ್ರೀಬಲ್ಲಾಳಪಂಡಿತವಿರಚಿತಃ ಶ್ರೀಮನ್ಮಹಾರಾಜಾದಿರಾಜಸ್ಯ ಧಾರಾನಗರಾಧೀಶ್ವರಸ್ಯ ಭೋಜರಾಜಸ್ಯ ಪ್ರಬಂಧಃ ಸಮಾಪ್ತಿಂ ಅಫಾಣೀತ್. ಅಫಾಣೀತ್ ನಾಮ ಅಗಚ್ಚತ್, ಸಮಾಪ್ತಿಂ ಪ್ರಾಪ್ನೋತ್, ಸಮಾಪ್ತಿಂ ಅಗಚ್ಚತ್. ಏವಂ ಭೋಜರಾಜಸ್ಯ ಪ್ರಬಂಧಃ ಭೋಜಪ್ರಬಂಧಃ ಸಮಾಪ್ತಿಂ ಅಗಚ್ಚತ್ ಇತಿ ಶ್ರಂ. पुस्तकं समाप्तमेव. पुनः किरातार्जुनीयमेव पठामः. मध्ये समयः अस्ति चेत् श्वः पुनः कदाचित् इतराः कथाः श्रावयामः. समयः अस्ति चेत् तदस्ति बाधति बाधते तस्य कथा अस्ति. न तदस्ति. किं भोजराजोपि वेषपरिवर्तनं कृत्वा गच्छन् आसीत्. काष्ठविक्रेता कश्चन अस्ति, सः अस्ति. तम् एषः पृच्छति, अपि भारभराक्रान्तः स्कन्धः किं तव बाधति इति किमपि पृच्छति. सः भारं वहन् अस्ति, तव स्कन्धः बाधति किम् इति पृच्छति. तदा सः उत्तरं वदति, न तथा बाधते राजन् यथा बाधति बाधते. बहु बाधां न जनयति. भवान् बाधति इति वदति किल, अपशब्दप्रयोगं करोति. बाधति मां बहु बाधते. एषः भारः न तथा बाधते राजन् यथा बाधति बाधते इति. पुनः एकं लघुप्रसङ्गं वदामि. राजा कस्मैचित् राजानं कश्चन कविः स्तौति. किमिति चेत् कङ्कणं नयनद्वन्द्वे वदन्तु तिलकं करपल्लवे अहोभूषणवैचित्र्यं भोजप्रत्यर्थियोषिता. हे भोजराज, भवतः प्रत्यर्थिनः ये सन्ति, प्रत्यर्थी नाम शत्रु, शत्रूणां स्त्रियः सन्ति किल, तासां वेशभूषादिषु बहु वैचित्र्यमस्ति. वेशभूषादिषु बहु वैचित्र्यमस्ति. किमिति चेत् कङ्कणं नयनद्वन्द्वे. अन्याः सर्वाः महिलाः कङ्कणं कुत्र धरन्ति इति चेत् हस्ते एव धरन्ति. किन्तु एताः भवतः शत्रोः पत्न्यः अथवा शत्रूणां पत्न्यः याः सन्ति, ताः कङ्कणं कुत्र इति चेत् नयनद्वन्द्वे कङ्कणं धरन्ति. कङ्कणं नयनद्वन्द्वे तिलकं करपल्लवे. सर्वाः तिलकं कुत्र धरन्ति इति चेत् ललाटे तिलकं धरन्ति. इदानीं भवतः शत्रुस्त्रियः तिलकं कुत्र धरन्ति इति चेत् करपल्लवे, पल्लवसदृशे करे इदानीं तिलकं धरन्ति ताः सर्वाः. तिलकं करपल्लवे अहो भूषणवैचित्र्यम्, अलङ्काराणां वैचित्र्यमिदं हे भोज तव प्रत्यर्थिस्त्रीणाम् एवम् अलङ्कारे वैचित्र्यम् इति सः वर्णयति. राजा अत्यन्तं सन्तुष्टः भूत्वा अक्षरलक्षं ददौ. किमर्थं? समीचीनमस्ति वा नास्ति वा? कथम् इति चेत् अर्थः अस्माभिः अवगन्तव्यः. राजा किं करोति इति चेत् सर्वान् शत्रून् मारयति. तदा शत्रुस्त्रियः याः सन्ति तासां नयनद्वन्द्वे किं भवति इति चेत् कङ्कणं भवति. कङ्कणं नाम एतं न, कङ्कणं. कं नाम जलं, जलकणाः भवन्ति. कङ्कणं भवति. तासां नयने किं भवति इति चेत् कङ्कणं भवति. पतिः मृतः इति ताः सर्वाः रोदनं कुर्वन्ति. अतः तासां नयनद्वन्द्वे किमस्ति इति चेत् कङ्कणमस्ति. अतः नयनद्वन्द्वे कङ्कणमस्ति.
करपल्लवे किमस्ति इति चेत् तिलकम् अस्ति। कोऽपि मृतः चेत् तस्मै अन्ते तिलतर्पणं यच्छन्ति, तिलमेव तिलकम्। अतः तस्मै तिलकदानं कर्तुं हस्ते तिलं संस्थाप्य ताः स्थिताः सन्ति। अतः हस्ते किमस्ति इति चेत् तिलमस्ति, तिलमेव तिलकम्। अतः करपल्लवे किमस्ति इति चेत् तिलमस्ति, तिलकम् अस्ति। नाम मृतस्य अन्तिमसंस्कारं कर्तुं ताः इदानीं हस्ते तिलं स्थापयित्वा उपविष्टाः सन्ति। अतः भवतः शत्रुस्त्रीणाम् एतादृशी अवस्था अस्ति। किमस्ति इति चेत् नयनद्वन्द्वे कङ्कणमस्ति, करपल्लवे तिलकमस्ति। अहो भवतः शत्रुस्त्रीणाम् आभरणवैचित्र्यम् इति सः वर्णितवान्। चमत्कारः अस्ति इति श्रुत्वा सः अक्षरलक्षं दत्तवान्। अहोभूषणवैचित्र्यं भोजप्रत्यर्थियोषितां, भोजप्रत्यर्थियोषितां, प्रत्यर्थी शत्रुः, शत्रुयोषितां, शत्रुस्त्रीणां भूषणवैचित्र्यम्। एवम् अतः एतद् पुस्तकं कुत्र प्राप्यते इति भगिनी पृष्टवती, उदया भगिनी अड्रेस् सङ्गृहीतवती। इत्युक्ते बहुविधानि भवन्ति। एतद् इङ्ग्लिश् ट्रान्स्लेशन् सहितं दिल्लीनगरे लाल् बहदूर् विद्यापीठम् इत्यस्ति, तैः प्रकाशितम्। एतत् इङ्ग्लिश् अर्थसहितमस्ति। एतत् श्लोकाः अपि इङ्ग्लिश् श्लोकरूपेण पोयं रूपेण अनूदिताः सन्ति। इतोपि सरलमपि लभ्यते, हिन्दी टीकासहितं लभ्यते। तद् कुत्र इत्यादिकं द्रष्टव्यं। स्वीकृत्य भवन्तः स्वयमपि पठितुं शक्नुवन्ति स्वल्पप्रयत्नेन। अतः भोजप्रबन्धस्य भाषा नातिकठिना, नाम भवन्तः अनुभूतवत्यः इदानीम् अतिकठिना नास्ति, इति सरला अस्ति। तथैव अतीव कुतूहलमपि जनयति। एतादृशविशेषाः अपि सन्ति, अतः कौतुकमपि जनयति। अतः उत्साहेन भवन्तः पठितुं शक्नुवन्ति। अतः स्वीकृत्य भवन्तः पठन्तु इति निवेदनं करोमि। प्रातः मया कथनसमये एकः दोषः उक्तः, ह्यः अपि एकः दोषः उक्तः स्मरामि। प्रतोली इत्यस्य अर्थः राजभवनम् इति मया उक्तमासीत्। प्रतोली इत्यस्य अर्थः राजमार्गः, हैवे, राजमार्गः इत्यर्थे प्रतोली इति शब्दः अस्ति। तत्र भोजप्रबन्धे यदा भोजराजं मारयितुं सः नीतवान् वत्सराजः, तदा अश्वशालासु वाजिशालासु सर्वत्र अस्ति, गजशालासु प्रतोलीषु सर्वत्र प्रतोली इति शब्दः गच्छति। प्रतोली शब्दस्य अहं राजभवनम् इति अर्थम् उक्तवान्, राजभवनं न राजमार्गः इत्यर्थः प्रतोलीषु इत्यस्य एकः अंशः। द्वितीयः अंशः, अद्य प्रातःकाले अपाठी, अनन्तरं तेन अवोचि इत्यादीनि रूपाणि भवन्ति। कर्मणि लकारः इत्युक्तवान्, कर्मणि लकारः एव, किन्तु कर्मणि लिट् लकारः न, कर्मणि लुङ् लकारः। भूतकालार्थे एव मया गतम् इत्यर्थे मया अगामि इति वक्तुं शक्यते। मया पठितम् इत्यर्थे मया अपाठी, तत् कर्मणि लुङ् लकारस्य रूपम्। अहं कर्मणि लिट् लकारः इत्युक्तवान्, पत्नी परिष्कारं कृतवती, अतः कर्मणि लुङ् लकारः।